हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुम् हुवेम प्रातर्जितम् भगमुग्रगुम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षीत्याह भग प्रणेतर्भग सत्यराधो भगे माम् धियमुदवदन्नः भग प्रणो जनयगोभिरश्वैर्भग प्रणृभिर्नृवन्तः स्याम उतेदानीम् भगवन्तः स्यामोत प्रवित्व उत मध्ये अह्ना उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुमस्तु देवास्तेन वयम् भगवन्तः स्याम तम् त्वा भग सर्व इज्यो हवीमि स नो भगपुरयेता भवेह समद्धरा योषसो नमम् तदधिक्रावे वशुचये पदाय अर्वाचीनम् वसुविदम् भगन्नो रथमिवाश्वाभाजिन आवहन्तु अश्वावतेर्गोमतेर्न उषासो वीरवतेः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीणा यूयम् पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुम् सन्तमथा भागम् जिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु ॐ शान्तिः शान्तिः शान्तिः। प्रगुम् हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुम् हुवेम प्रातर्जितम् भगमुग्रगुम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षीत्याह भग प्रणेतर्भग सत्यराधो भगे माम् धियमुदवदन्नः भग प्रणो जनयगोभिरश्वैर्भग प्रणृभिर्नृवन्तः स्याम उतेदानीम् भगवन्तः स्यामोत प्रवित्व उत मध्ये अह्ना उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुमस्तु देवास्तेन वयम् भगवन्तः स्याम तम् त्वा भग सर्व इज्यो हवीमि स नो भगपुरयेता भवेह समद्धरा योषसो नमम् तदधिक्रावे वशुचये पदाय अर्वाचीनम् वसुविदम् भगन्नो रथमिवाश्वाभाजिन आवहन्तु अश्वावतेर्गोमतेर्न उषासो वीरवतेः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीणा यूयम् पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुम् सन्तमथा भागम् जिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु ॐ शान्तिः शान्तिः शान्तिः। प्रगुम् हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुम् हुवेम प्रातर्जितम् भगमुग्रगुम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षीत्याह भग प्रणेतर्भग सत्यराधो भगे माम् धियमुदवदन्नः
भगप्रणो जनयगो भिरश्वैर् भगप्रणृभिर्नृवन्तस्याम उते दानीम् भगवन्तस्यामोत प्रवित्व उत मध्ये अह्ना उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयम् भगवन्तस्याम तम् त्वा भग सर्व इज्यो हवीमि स नो भगपुरयेता भवेह समध्वरा योषसो नमम् तदधिक्रावे वशुचये पदाय अर्वाचीनम् वसुविदम् भगन्नो रथमिवाश्वाभाजिन आवहन्तु अश्वावतेर्गोमतेर्न उषासो वीरवतेः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीणा यूयम् पात स्वस्तिभिः सदा नः यो मा आज्ञे भागिनगुम् सन्तमथा भागम् जिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु ॐ शान्तिः शान्तिः शान्तिः।